त्रशीर्षा पुरुषा सहस्राक्ष सहस्रपात् सा भूमिं विश्वतो वृत्वा यच्चतिष्ठद्दशाङ्गुलम् पुरुष यवेदकं सर्वं यद्भूतं यच्च भव्यं उतामृतत्वशेषानः यतन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागुच्च पौरुषा पादस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धावुदयः पुरुषः पादस्यः पवात् पुनः ततो विश्वं विक्रमतो शासनानशने अपि तस्मात् विराजजायत विराजो अधिपुरुषः सजातोच्चरिच्यत पश्चात् भूमिमतो परः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तोऽस्यासीराज्यं ग्रीष्मशरद्भिः सप्तास्यासन्पर्दयः त्रिसप्तसमितकृताः देवा यज्ञं तन्वाना अपद्धन् पुरुषं वशं तं निघ्नं वर्षि प्रोक्षन् पुरुषो जातमकृतः तेन देवा अयजन्त साध्यार्षस्य तस्माज्जाता अजावयः यत्पुरुषं जददुः कथिताव्यकल्पेन मुखं किमस्य को बाहु कावूरोपादावुच्येते ब्राह्मणोच्च मुखमासीत् बाहुराजन्यकृतः ऊरो तदेश्य द्वैष्यः पद्वागं शूद्रो अजायत चन्द्रमा मनसोज्जातः चक्षो सूर्यो अजायन्त मुखादिन्द्रश्च अग्निश्च प्राणाद्भाजिरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोज्जो समुत्तदा पद्यागं दिशश्रोत्रात् तदा लोकागमकल्पयन् वेदाहमेतं व्रजं महान्तं आदित्यवर्णं नोस्वारे सर्वाणि रूपाणि विचिच्यतेरः नामान् कृत्वा वृन्दाश्चेदादा प्रस्ताज्यमुदाजहारा आचक्रप्रविद्धान् प्रत्यस्त्रस्त्रः प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्यद्धीरा आप्रजान्ति योनिमरीचीनां परिमिच्यन्ते वेदसः यो देवेभ्यो आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोर्चाय ब्राह्मये रुचं ब्राह्मं जयन्तः देवाग्रे तद्ब्रोन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा